नमो रुद्राय विष्णवे मृत्युर्मे पाहि तदा शिवो जातं प्रमध्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमान् भवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रधराय नमः सर्वभूतमनाय नमो बलाम्बराय नमः घोरेभ्यो घोरेभ्यो घोरघोरदेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवोऽपि अस्तु सदा शिवो हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव देवः कर्तासि।